श्री शनैश्चर स्तोत्र विनियोगः। ओम अस्य श्री शनैश्चर स्तोत्र महामन्त्रस्य काश्यप ऋषिः अनुष्टुप् छन्दः। शनैश्चरो देवता शं बीजं नम शक्तिः मम कीलकं। शनैश्चर प्रसाद सिद्ध्यर्थे जपे विनियोगः। चापासनो गृध्ररथस्तु नीलः प्रत्यङ्मुखः काश्यप गोत्र जातः। शशोल चापेषु गदाधरो व्यात् सौराष्ट्रदेश प्रभवश्च सौरिः। नीलांबरो नीलवपुः किरीटी गृध्रासनस्थो विकृताननश्च। केयूरहाराद्विभूषिताङ्गः सदास्तु मे मन्दगतिः प्रसन्नः। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने नमः सर्वात्मने तुभ्यं नमो नीलांबराय च। द्वादशाष्टमजन्मानि द्वितीयान्तेषु राशिषु ये ये मे सङ्गता दोषाः सर्वे नश्यन्तु वै प्रभो। सूत उवाच शृणुध्वं मुनयः सर्वे शनिपीडाहरं शुभं शनिप्रीतिकरं स्तोत्रं सर्वाभीष्टफलप्रदं। पुरा कैलासशिखरे पार्वत्यै शङ्करेण च उपदिष्टं शनिस्तोत्रं प्रवक्ष्यामि तपोधनाः। रघुवंशेति विख्यातो राजा दशरथः प्रभुः बभूव चक्रवर्ती च सप्तद्वीपाधिपो बली। कृत्तिकान्ते शनौ याते दैवज्ञैर्ज्ञापितो हि सः। रोहिणी शकटं भित्त्वा शनिर्यास्यति साम्प्रतम्। इत्थं शकटभेदेन सुरासुरभयङ्करं। द्वादशाब्दं तु दुर्भिक्षं भविष्यति सुदारुणं। देशाश्च नगरग्रामाः भयभीताः समन्ततः। ब्रुवन्ति सर्वलोकानां भयमेतत्समागमम्। एवमुक्तस्तवो वाक्यं मन्त्रिभिः सह पार्थिवः। व्याकुलं तु जगद्दृष्ट्वा पौरजानपदादिकं। पप्रच्छ प्रयतो राजा वसिष्ठ प्रमुखान् ऋषीन्। समाधानं किमस्यास्ति ब्रूत मे मुनिसत्तमाः। प्रजानां परिरक्षायै सर्वज्ञाः सर्वदर्शिनः। तच्छ्रुत्वा मुनयः सर्वे प्रोचुरस्य बलं महत्। शनैश्चरेण शकटे तस्मिन् भिन्ने कुतः प्रजाः। अयं योगो ह्यसाध्यं तु शक्रब्रह्मादिभिस्तथा। स तु सञ्चिन्त्य मनसा सहसा पुरुषर्षभः। समादाय धनुर्दिव्यं दिव्यायुधसमन्वितं। रथमारुह्य वेगेन गतो नक्षत्रमण्डलं। सपादयोजनं लक्ष्यं सूर्यस्योपरि संस्थितं। रोहिणीं पृष्ठतः स्थाप्य राजा दशरथस्तदा। रथे तु काञ्चने दिव्ये सर्वरत्नविभूषिते। हंसवर्णहयैर्युक्ते महाकेतो समुच्चिते। दीप्यमानो महारक्त किरीटकटकादिभिः। बभ्राज स तदाकाशे द्वितीय इव भास्करः। आकर्णपूर्णचापेन संहारास्त्रं न्ययोजयत। संहारास्त्रं शनिर्दृष्ट्वा सुरासुरभयङ्करं। कृत्तिकान्ते तदा स्थित्वा प्रविशन् किल रोहिणीं। दृष्ट्वा दशरथं चाग्रे तस्थौ स भ्रिकुटीमुखः। हसित्वा तद्भयात् सौरिर्हृदं वचनमब्रवीत्। पौरुषं तव राजेन्द्र सुरासुरभयङ्करं। देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः। मयावलोकिताः सर्वे दैन्यमाशो व्रजन्ति ते। तुष्टोऽहं तव राजेन्द्र तपसा पौरुषेण च। वरं ब्रूहि प्रदास्यामि मनसा यदभीप्सितं। दशरथ उवाच अद्य प्रभृति मे राष्ट्रे पीडा कार्या न कस्यचित्। रोहिणीं भेदयित्वा तु न गन्तव्यं त्वया शने। सरितः सागराः सर्वे
यावच्चन्द्रार्कमेदिनी द्वादशाब्दं तु दुर्भिक्षं न कदाचिद् भविष्यति याचितं तु मया सौरे नान्यमिच्छाम्यहं वरम् एवमस्त्विति सुप्रीतो वरं प्रादात्तु शाश्वतम् कीर्तिरेषा त्वदीया च त्रैलोक्ये संभविष्यति प्राप्य चैनं वरं राजा कृतकृत्यो भवत्तदा एवं वरं तु संप्राप्य हृष्टरोमास पार्थिवः रथोपस्थे धनुः स्थाप्य भूत्वा चैव कृताञ्जलिः ध्यात्वा सरस्वतीं देवीं गणनाथं विनायकं राजा दशरथ स्तोत्रं सौरेरिदमथाकरोत् दशरथ उवाच नमः कृष्णाय नीलाय शिखकण्ठनिभाय च नमो नीलमुखाब्जाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः पुरुषनेत्राय स्थूलरोणे नमो नमः नमो नित्यं शुद्धार्ताय अतृप्ताय नमो नमः नमो दीर्घाय शुष्काय कालदष्ट्राय ते नमः नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः नमो घोराय रौद्राय भीषणाय करालिने नमस्ते सर्वभक्षाय वलीमुख नमोऽस्तु ते सूर्यपुत्रे नमस्तेस्तु भास्करो भयदायिने अधोष्टदृष्टे नमस्तेस्तु संवर्तक नमो नमः नमो मंदगते तुभ्यं नस्त्रिषाय नमो नमः नमो दुःसहदेहाय नित्ययोगरताय च ज्ञानदृष्टे नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि त्वं राज्यं क्रुद्धो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वयावलोकिताः सर्वे दैन्यमाशो व्रजन्ति ते ब्रह्मा शक्रो यमश्चैव ऋषयः सप्तसागराः राज्यभ्रष्टा भवन्तीह तव दृष्ट्यावलोकिताः देशाश्च नगरग्रामाः द्वीपाश्च गिरयस्तथा सरितः सागराः सर्वे नाशं यान्ति समूलतः प्रसादं कुरु मे सौरे वरदोऽसि महाबलम् एवमुक्तस्तदा सौरिः ग्रहराजो महाबलः अब्रवीच्च शनिर्वाक्यं हृष्टरोमास भास्करिः शनिरुवाच तुष्टोऽहं तव राजेन्द्र स्तोत्रेणानेन सुव्रतं वरं ब्रूहि प्रदास्यामि मनसा यदभीप्सितं दशरथ उवाच प्रसन्नो यदि मे सौरे पीडां कुरु न कस्यचित् देवासुरमनुष्याणां पशुपन्नगपक्षिणां शनिरुवाच ग्रहणाच्च ग्रहाज्ञेयाः ग्रहाः पीडाकरः स्मृताः अदेयोऽपि वरोऽस्माभिः तुष्टोऽहं तु ददामि ते देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः पशुपक्षी मृगा वृक्षाः पीडां मुञ्चन्तु सर्वदा त्वया प्रोक्तमिदं स्तोत्रं यः पठेदिह मानवः एककालं क्वचित् कालं पीडां मुञ्चामि तस्य वै मृत्युस्थानगतो वापि जन्मव्ययगतोऽपि वा पठति श्रद्धया युक्तः शुचिः स्नात्वा समाहितः शमीपत्रेः समभ्यर्च्य प्रतिमां लोहजां मम माशोदनं तिलेर्मिश्रं दद्याल्लोहं तु दक्षिणां कृष्णाङ्गां महिषीं वस्त्रं मामुद्दिश्य द्विजायतये मद्दिने तु विशेषेण स्तोत्रेणानेन पूजयेत् पूजयित्वा जपेत स्तोत्रं भुक्त्वा चैव कृताञ्जलिः तस्य पीडां न चैवाहं करिष्यामि कदाचन गोचरे जन्मलग्ने वा दशाश्वन्तरदशासु च रक्ष्यामि सततं तस्य पीडास्त्वन्यग्रहस्य च अनेनैव प्रकारेण पीडामुक्तं जगद्भवेत् सूत उवाच
वरद्वयं तु सम्प्राप्य राजा दशरथस्तदा मेने कृतार्थमात्मानं नमस्कृत्य शनैश्चरं शनिना चाभ्यनुज्ञातः स्वस्थानमगमत् नृपः स्वस्थानं च ततो गत्वा प्राप्तकामो भवत्तदा कोणः शनैश्चरो मन्दः छायाहृदयनन्दनः मार्ताण्डदस्तथा शौरिः पातङ्गिर्गृहनायकः ब्रह्मण्यः क्रूरकर्मा च नीलवस्त्रोञ्जनद्युतिः 12 नामानि यः पठेच्च दिने दिने विषमस्थोऽपि भगवान् सुप्रीतस्तस्य जायते मन्दवारे शुचिः स्नात्वा मिताहारो जितेन्द्रियः तद्वर्णकुसुमैर्युक्तं सर्वाङ्गं द्विजसत्तमाः पूरयित्वान्नपानाद्यः स्तोत्रं यः प्रयतः पठेत् पुत्रकामो लभेत् पुत्रं धनकामो लभेत् धनं राज्यकामो लभेत् राज्यं जयार्थी विजयी भवेत् आयुष्कामो लभेदायुः श्रीकामः श्रियमाप्नुयात् यद्यदिच्छति तत्सर्वं भगवान् भक्तवत्सलः चिन्तितानि च सर्वाणि ददाति च न संशयः चापासनो गृध्ररथस्तु नीलः प्रत्यङ्मुखः काश्यपगोत्रजातः शशोलचापेषु गदाधरो व्यात् सौराष्ट्रदेशप्रभवश्च सौरिः नीलाम्बरो नीलवपुः किरीटी गृध्रासनस्थो विकृताननश्च केयूरहाराद्विभूषिताङ्गः सदास्तु मे मन्दगतिः प्रसन्नः शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने नमः सर्वात्मने तुभ्यं नमो नीलाम्बराय च 12 द्वितीयान्तेषु राशिषु ये ये मे संगता दोषाः सर्वे नश्यन्तु वै प्रभो सूत उवाच शृणुध्वं मुनयः सर्वे शनिपीडाहरं शुभं शनिप्रीतिकरं स्तोत्रं सर्वाभीष्टफलप्रदं पुरा कैलासशिखरे पार्वत्यै शङ्करेण च उपदिष्टं शनिस्तोत्रं प्रवक्ष्यामि तपोधनाः रघुवंशेति विख्यातो राजा दशरथः प्रभुः बभूव चक्रवर्ती च सप्तद्वीपाधिपो बली कृत्तिकान्ते शनौ याते दैवज्ञैर्ज्ञापितो हि सः रोहिणी शकटं भित्त्वा शनिर्यास्यति साम्प्रतम् इत्थं सकटभेदेन सुरासुरभयङ्करं 12 तु दुर्भिक्षं भविष्यति सुदारुणम् देशाश्च नगरग्रामाः भयभीताः समन्ततः ब्रुवन्ति सर्वलोकानां भयमेतत्समागमम् एवमुक्तस्तवो वाक्यं मन्त्रिभिः सह पार्थिवः व्याकुलं तु जगद्दृष्ट्वा पौरजानपदादिकं पप्रच्छ प्रयतो राजा वसिष्ठ प्रमुखान् ऋषीन् समाधानं किमस्यास्ति ब्रूत मे मुनिसत्तमाः प्रजानां परिरक्षायै सर्वज्ञाः सर्वदर्शिनः तच्छ्रुत्वा मुनयः सर्वे प्रोचुरस्य बलं महत् शनैश्चरेण शकटे तस्मिन् भिन्ने कुतः प्रजाः अयं योगो ह्यसाध्यं तु शक्रब्रह्मादिभिस्तथा स तु सञ्चिन्त्य मनसा सहसा पुरुषर्षभः समादाय धनुर्दिव्यं दिव्यायुधसमन्वितं रथमारुह्य वेगेन गतो नक्षत्रमण्डलं सपादयोजनं लक्ष्यं सूर्यस्योपरि संस्थितं रोहिणीं पृष्ठतः स्थाप्य राजा दशरथस्तदा रथे तु काञ्चने दिव्ये सर्वरत्नविभूषिते हंसवर्णहयैर्युक्ते महाकेतो समुच्चिते दीप्यमानो महारक्त किरीटकटकादिभिः बभ्राज स तदाकाशे द्वितीय इव भास्करः आकर्णपूर्णचापेन संहारास्त्रं न्ययोजयत संहारास्त्रं शनिर्दृष्ट्वा
सुरासुरभयङ्करं कृत्तिकान्ते तदा स्थित्वा प्रविशन् किल रोहिणीं दृष्ट्वा दशरथं चाग्रे तस्थौ स भ्रिकुटीमुखः हसित्वा तद्भयात् सौरिर्हृदं वचनमब्रवीत् पौरुषं तव राजेन्द्र सुरासुरभयङ्करं देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः मयावलोकिताः सर्वे दैन्यमाशो व्रजन्ति ते तुष्टोऽहं तव राजेन्द्र तपसा पौरुषेण च वरं ब्रूहि प्रदास्यामि मनसा यदभीप्सितं। दशरथ उवाच अद्य प्रभृति मे राष्ट्रे पीडा कार्या न कस्यचित् रोहिणीं भेदयित्वा तु न गन्तव्यं त्वया शनैः सरितः सागराः सर्वे यावच्चन्द्रार्कमेदिनी द्वादशाब्दं तु दुर्भिक्षं न कदाचिद् भविष्यति याचितं तु मया सौरे नान्यमिच्छाम्यहं वरम् एवमस्त्विति सुप्रीतो वरं प्रादात्तु शाश्वतं कीर्तिरेषा त्वदीया च त्रैलोक्ये संभविष्यति प्राप्य चैनं वरं राजा कृतकृत्यो भवत्तदा एवं वरं तु सम्प्राप्य हृष्टरोमास पार्थिवः रथोपस्थे धनुः स्थाप्य भूत्वा चैव कृताञ्जलिः त्यात्वा सरस्वतीं देवीं गणनाथं विनायकं राजा दशरथ स्तोत्रं सौरेरिदमथाकरोत्। दशरथ उवाच नमः कृष्णाय नीलाय शिखिकण्ठनिभाय च नमो नीलमुखाब्जाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः पुरुषनेत्राय स्थूलरोणे नमो नमः नमो नित्यं शुद्धार्ताय अतृप्ताय नमो नमः नमो दीर्घाय शुष्काय कालदष्ट्राय ते नमः नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः नमो घोराय रौद्राय भीषणाय करालिने नमस्ते सर्वभक्षाय वलीमुख नमोऽस्तु ते सूर्यपुत्रे नमस्तेस्तु भास्करो भयदायिने अधोष्टदृष्टे नमस्तेस्तु संवर्तक नमो नमः नमो मंदगते तुभ्यं नस्त्रिषाय नमो नमः नमो दुःसहदेहाय नित्ययोगरताय च ज्ञानदृष्टे नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि त्वं राज्यं क्रुद्धो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वयावलोकिताः सर्वे दैन्यमाशो व्रजन्ति ते ब्रह्मा शक्रो यमश्चैव ऋषयः सप्तसागराः राज्यभ्रष्टा भवन्तीह तव दृष्ट्यावलोकिताः देशाश्च नगरग्रामाः द्वीपाश्च गिरयस्तथा सरितः सागराः सर्वे नाशं यान्ति समूलतः प्रसादं कुरु मे सौरे वरदोऽसि महाबलम् एवमुक्तस्तदा सौरिः ग्रहराजो महाबलः अब्रवीच्च शनिर्वाक्यं हृष्टरोमास भास्करिः शनिरुवाच तुष्टोऽहं तव राजेन्द्र स्तोत्रेणानेन सुव्रतं वरं ब्रूहि प्रदास्यामि मनसा यदभीप्सितं। दशरथ उवाच प्रसन्नो यदि मे सौरे पीडां कुरु न कस्यचित् देवासुरमनुष्याणां पशुपन्नगपक्षिणां। शनिरुवाच ग्रहणाच्च ग्रहाज्ञेयाः ग्रहाः पीडाकरः स्मृताः अदेयोऽपि वरोऽस्माभिः तुष्टोऽहं तु ददामि ते देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः पशुपक्षी मृगा वृक्षाः पीडां मुञ्चन्तु सर्वदा त्वया प्रोक्तमिदं स्तोत्रं यः पठेदिह मानवः एककालं क्वचित् कालं पीडां मुञ्चामि तस्य वै मृत्युस्थानगतो वापि
जन्मव्ययगतोऽपि वा पठति श्रद्धया युक्तः शुचिः स्नात्वा समाहितः शमीपत्रेः समभ्यर्च्य प्रतिमां लोहजां मम माशोदनं तिलेर्मिश्रं दद्याल्लोहं तु दक्षिणां कृष्णाङ्गां महिषीं वस्त्रं मामुद्दिश्य द्विजायतये मद्दिने तु विशेषेण स्तोत्रेणानेन पूजयेत् पूजयित्वा जपेत स्तोत्रं भुक्त्वा चैव कृताञ्जलिः तस्य पीडां न चैवाहं करिष्यामि कदाचन गोचरे जन्मलग्ने वा दशाश्वन्तरदशासु च रक्षामि सततं तस्य पीडास्त्वन्यग्रहस्य च अनेनैव प्रकारेण पीडामुक्तं जगद्भवेत् सूत उवाच वरद्वयं तु सम्प्राप्य राजा दशरथस्तदा मेने कृतार्थमात्मानं नमस्कृत्य शनैश्चरं शनिना चाभ्यनुज्ञातः स्वस्थानमगमत् नृपः स्वस्थानं च ततो गत्वा प्राप्तकामोऽभवत्तदा कोणः शनैश्चरो मन्दः छायाहृदयनन्दनः मार्ताण्डदस्तथा शौरिः पातङ्गिर्गृहनायकः ब्रह्मण्यः क्रूरकर्मा च नीलवस्त्रोञ्जनद्युतिः द्वादशैतानि नामानि यः पठेच्च दिने दिने विषमस्थोऽपि भगवान् सुप्रीतस्तस्य जायते मन्दवारे शुचिः स्नात्वा मिताहारो जितेन्द्रियः तद्वर्णकुसुमैर्युक्तं सर्वाङ्गं द्विजसत्तमाः पूरयित्वान्नपानाद्यः स्तोत्रं यः प्रयतः पठेत् पुत्रकामो लभेत् पुत्रं धनकामो लभेत् धनं राज्यकामो लभेत् राज्यं जयार्थी विजयी भवेत् आयुष्कामो लभेदायुः श्रीकामः श्रियमाप्नुयात् यद्यदिच्छति तत्सर्वं भगवान् भक्तवत्सलः चिन्तितानि च सर्वाणि ददाति च न संशयः चापासनो गृध्ररथस्तु नीलः प्रत्यङ्मुखः काश्यपगोत्रजातः शशोलचापेषु गदाधरो व्यात् सौराष्ट्रदेशप्रभवश्च सौरिः नीलाम्बरो नीलवपुः किरीटी गृध्रासनस्थो विकृताननश्च केयूरहाराद्विभूषिताङ्गः सदास्तु मे मन्दगतिः प्रसन्नः शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने नमः सर्वात्मने तुभ्यं नमो नीलाम्बराय च द्वादशाष्टमजन्मानि द्वितीयान्तेषु राशिषु ये ये मे सङ्गता दोषाः सर्वे नश्यन्तु वै प्रभो सूत उवाच शृणुध्वं मुनयः सर्वे शनिपीडाहरं शुभं शनिप्रीतिकरं स्तोत्रं सर्वाभीष्टफलप्रदं पुरा कैलासशिखरे पार्वत्यै शङ्करेण च उपदिष्टं शनिस्तोत्रं प्रवक्ष्यामि तपोधनाः रघुवंशेति विख्यातो राजा दशरथः प्रभुः बभूव चक्रवर्ती च सप्तद्वीपाधिपो बली कृत्तिकान्ते शनौ याते दैवज्ञैर्ज्ञापितो हि सः रोहिणी शकटं भित्त्वा शनिर्यास्यति साम्प्रतम् इत्थं सकटभेदेन सुरासुरभयङ्करं द्वादशाब्दं तु दुर्भिक्षं भविष्यति सुदारुणम् देशाश्च नगरग्रामाः भयभीताः समन्ततः ब्रुवन्ति सर्वलोकानां भयमेतत्समागमम् एवमुक्तस्तवो वाक्यं मन्त्रिभिः सह पार्थिवः व्याकुलं तु जगद्दृष्ट्वा पौरजानपदादिकं पप्रच्छ प्रयतो राजा वसिष्ठ प्रमुखान् ऋषीन् समाधानं किमस्यास्ति ब्रूत मे मुनिसत्तमाः प्रजानां परिरक्षायै सर्वज्ञाः सर्वदर्शिनः तच्छ्रुत्वा मुनयः सर्वे प्रोचुरस्य बलं महत् शनैश्चरेण शकटे तस्मिन् भिन्ने कुतः प्रजाः अयं योगो ह्यसाध्यं तु
शक्रब्रह्मादिभिस्तथा स तु संचिन्त्य मनसा सहसा पुरुषर्षभः समादाय धनुर्दिव्यं दिव्यायुधसमन्वितं रथमारुह्य वेगेन गतो नक्षत्रमण्डलं सपादयोजनं लक्ष्यं सूर्यस्योपरि संस्थितं रोहिणीं पृष्ठतः स्थाप्य राजा दशरथस्तदा रथे तु काञ्चने दिव्ये सर्वरत्नविभूषिते हंसवर्ण हयैर्युक्ते महाकेतो समुच्चिते दीप्यमानो महारक्त किरीट कटकादिभिः बभ्राज स तदाकाशे द्वितीय इव भास्करः आकर्णपूर्णचापेन संहारास्त्रं न्ययोजयत संहारास्त्रं शनिर्दृष्ट्वा सुरासुरभयङ्करं कृत्तिकान्ते तदा स्थित्वा प्रविशन् किल रोहिणीं दृष्ट्वा दशरथं चाग्रे तस्थौ स भ्रिकुटीमुखः हसित्वा तद्भयात् सौरिर्हृदं वचनमब्रवीत् पौरुषं तव राजेन्द्र सुरासुरभयङ्करं देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः मयावलोकिताः सर्वे दैन्यमाशो व्रजन्ति ते तुष्टोऽहं तव राजेन्द्र तपसा पौरुषेण च वरं ब्रूहि प्रदास्यामि मनसा यदभीप्सितं दशरथ उवाच अद्य प्रभृति मे राष्ट्रे पीडा कार्या न कस्यचित् रोहिणीं भेदयित्वा तु न गन्तव्यं त्वया शने सरितः सागराः सर्वे यावच्चन्द्रार्कमेदिनी द्वादशाब्दं तु दुर्भिक्षं न कदाचिद् भविष्यति याचितं तु मया सौरे नान्यमिच्छाम्यहं वरम् एवमस्त्विति सुप्रीतो वरं प्रादात्तु शाश्वतं कीर्तिरेषा त्वदीया च त्रैलोक्ये संभविष्यति प्राप्य चैनं वरं राजा कृतकृत्यो भवत्तदा एवं वरं तु सम्प्राप्य हृष्टरोमास पार्थिवः रथोपस्थे धनुः स्थाप्य भूत्वा चैव कृताञ्जलिः ध्यात्वा सरस्वतीं देवीं गणनाथं विनायकं राजा दशरथ स्तोत्रं सौरेरिदमथाकरोत् दशरथ उवाच नमः कृष्णाय नीलाय शिखकण्ठनिभाय च नमो नीलमुखाब्जाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः पुरुषनेत्राय स्थूलरोणे नमो नमः नमो नित्यं शुद्धार्ताय अतृप्ताय नमो नमः नमो दीर्घाय शुष्काय कालदष्ट्राय ते नमः नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः नमो घोराय रौद्राय भीषणाय करालिने नमस्ते सर्वभक्षाय वलीमुख नमोऽस्तु ते सूर्यपुत्रे नमस्तेस्तु भास्करो भयदायिने अधोष्टदृष्टे नमस्तेस्तु संवर्तक नमो नमः नमो मन्दगते तुभ्यं नस्त्रिषाय नमो नमः नमो दुःसहदेहाय नित्ययोगरताय च ज्ञानदृष्टे नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि त्वं राज्यं क्रुद्धो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वयावलोकिताः सर्वे दैन्यमाशो व्रजन्ति ते ब्रह्मा शक्रो यमश्चैव ऋषयः सप्तसागराः राज्यभ्रष्टा भवन्तीह तव दृष्ट्यावलोकिताः देशाश्च नगरग्रामाः द्वीपाश्च गिरयस्तथा सरितः सागराः सर्वे नाशं यान्ति समूलतः प्रसादं कुरु मे सौरे वरदोऽसि महाबलम् एवमुक्तस्तदा सौरिः ग्रहराजो महाबलः अब्रवीच्च शनिर्वाक्यं हृष्टरोमास भास्करिः शनिरुवाच
तुष्टोऽहं तव राजेन्द्र स्तोत्रेणानेन सुव्रता वरं ब्रूहि प्रदास्यामि मनसा यदभीप्सिता। दशरथ उवाच प्रसन्नो यदि मे सौरे पीडां कुरु न कस्यचित् देवासुरमनुष्याणां पशुपन्नगपक्षिणां। शनिरुवाच ग्रहणाच्च ग्रहाज्ञेयाः ग्रहाः पीडाकरः स्मृताः अदेयोऽपि वरोऽस्माभिः तुष्टोऽहं तु ददामि ते। देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः पशुपक्षी मृगा वृक्षाः पीडां मुञ्चन्तु सर्वदा। त्वया प्रोक्तमिदं स्तोत्रं यः पठेदिह मानवः एककालं क्वचित् कालं पीडां मुञ्चामि तस्य वै। मृत्युस्थानगतो वापि जन्मव्ययगतोऽपि वा पठति श्रद्धया युक्तः शुचिः स्नात्वा समाहितः। शमीपत्रेः समभ्यर्च्य प्रतिमां लोहजां मम माशोदनं तिलेर्मिश्रं दद्याल्लोहं तु दक्षिणां। कृष्णाङ्गां महिषीं वस्त्रं मामुद्दिश्य द्विजायतये मद्दिने तु विशेषेण स्तोत्रेणानेन पूजयेत्। पूजयित्वा जपेत स्तोत्रं भुक्त्वा चैव कृताञ्जलिः तस्य पीडां न चैवाहं करिष्यामि कदाचन। गोचरे जन्मलग्ने वा दशाश्वन्तरदशासु च रक्षामि सततं तस्य पीडास्त्वन्यग्रहस्य च। अनेनैव प्रकारेण पीडामुक्तं जगद्भवेत्। सूत उवाच वरद्वयं तु सम्प्राप्य राजा दशरथस्तदा मेने कृतार्थमात्मानं नमस्कृत्य शनैश्चरं शनिना चाभ्यनुज्ञातः स्वस्थानमगमत् नृपः। स्वस्थानं च ततो गत्वा प्राप्तकामोऽभवत्तदा। कोणः शनैश्चरो मन्दः छायाहृदयनन्दनः मार्ताण्डदस्तथा शौरिः पातङ्गिर्गृहनायकः ब्रह्मण्यः क्रूरकर्मा च नीलवस्त्रोञ्जनद्युतिः। द्वादशैतानि नामानि यः पठेच्च दिने दिने विषमस्थोऽपि भगवान् सुप्रीतस्तस्य जायते। मन्दवारे शुचिः स्नात्वा मिताहारो जितेन्द्रियः तद्वर्णकुसुमैर्युक्तं सर्वाङ्गं द्विजसत्तमाः। पूरयित्वान्नपानाद्यः स्तोत्रं यः प्रयतः पठेत् पुत्रकामो लभेत् पुत्रं धनकामो लभेत् धनं राज्यकामो लभेत् राज्यं जयार्थी विजयी भवेत्। आयुष्कामो लभेदायुः श्रीकामः श्रियमाप्नुयात्। यद्यदिच्छति तत्सर्वं भगवान् भक्तवत्सलः चिन्तितानि च सर्वाणि ददाति च न संशयः। चापासनो गृध्ररथस्तु नीलः प्रत्यङ्मुखः काश्यपगोत्रजातः शशोलचापेषु गदाधरो व्यात् सौराष्ट्रदेशप्रभवश्च सौरिः। नीलाम्बरो नीलवपुः किरीटी गृध्रासनस्थो विकृताननश्च केयूरहाराद्विभूषिताङ्गः सदास्तु मे मन्दगतिः प्रसन्नः। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने नमः सर्वात्मने तुभ्यं नमो नीलाम्बराय च। द्वादशाष्टमजन्मानि द्वितीयान्तेषु राशिषु ये ये मे सङ्गता दोषाः सर्वे नश्यन्तु वै प्रभो। सूत उवाच शृणुध्वं मुनयः सर्वे शनिपीडाहरं शुभं शनिप्रीतिकरं स्तोत्रं सर्वाभीष्टफलप्रदं। पुरा कैलासशिखरे पार्वत्यै शङ्करेण च उपदिष्टं शनिस्तोत्रं प्रवक्ष्यामि तपोधनाः। रघुवंशेति विख्यातो राजा दशरथः प्रभुः बभूव चक्रवर्ती च सप्तद्वीपाधिपो बली। कृत्तिकान्ते शनौ याते दैवज्ञैर्ज्ञापितो हि सः रोहिणी शकटं भित्त्वा शनिर्यास्यति साम्प्रतम्।
इत्थं सकटभेदेन सुरासुरभयङ्करं द्वादशाब्दं तु दुर्भिक्षं भविष्यति सुदारुणं देशाश्च नगरग्रामाः भयभीताः समन्ततः ब्रुवन्ति सर्वलोकानां भयमेतत्समागमम् एवमुक्तस्तवो वाक्यं मन्त्रिभिः सह पार्थिवः व्याकुलं तु जगद्दृष्ट्वा पौरजानपदादिकं पप्रच्छ प्रयतो राजा वसिष्ठ प्रमुखान् ऋषीन् समाधानं किमस्यास्ति ब्रूत मे मुनिसत्तमाः प्रजानां परिरक्षायै सर्वज्ञाः सर्वदर्शिनः तच्छ्रुत्वा मुनयः सर्वे प्रोचुरस्य बलं महत् शनैश्चरेण शकटे तस्मिन् भिन्ने कुतः प्रजाः अयं योगो ह्यसाध्यं तु शक्रब्रह्मादिभिस्तथा स तु संचिन्त्य मनसा सहसा पुरुषर्षभः समादाय धनुर्दिव्यं दिव्यायुधसमन्वितं रथमारुह्य वेगेन गतो नक्षत्रमण्डलं सपादयोजनं लक्ष्यं सूर्यस्योपरि संस्थितं रोहिणीं पृष्ठतः स्थाप्य राजा दशरथस्तदा रथे तु काञ्चने दिव्ये सर्वरत्नविभूषिते हंसवर्णहयैर्युक्ते महाकेतो समुच्चिते दीप्यमानो महारक्त किरीटकटकादिभिः बभ्राज स तदाकाशे द्वितीय इव भास्करः आकर्णपूर्णचापेन संहारास्त्रं न्ययोजयत संहारास्त्रं शनिर्दृष्ट्वा सुरासुरभयङ्करं कृत्तिकान्ते तदा स्थित्वा प्रविशन् किल रोहिणीं दृष्ट्वा दशरथं चाग्रे तस्थौ स भ्रिकुटीमुखः हसित्वा तद्भयात् सौरिर्हृदं वचनमब्रवीत् पौरुषं तव राजेन्द्र सुरासुरभयङ्करं देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः मयावलोकिताः सर्वे दैन्यमाशो व्रजन्ति ते तुष्टोऽहं तव राजेन्द्र तपसा पौरुषेण च वरं ब्रूहि प्रदास्यामि मनसा यदभीप्सितं दशरथ उवाच अद्य प्रभृति मे राष्ट्रे पीडाकार्या न कस्यचित् रोहिणीं भेदयित्वा तु न गन्तव्यं त्वया शने सरितः सागराः सर्वे यावच्चन्द्रार्कमेदिनी द्वादशाब्दं तु दुर्भिक्षं न कदाचिद् भविष्यति याचितं तु मया सौरे नान्यमिच्छाम्यहं वरम् एवमस्त्विति सुप्रीतो वरं प्रादात्तु शाश्वतं कीर्तिरेषा त्वदीया च त्रैलोक्ये संभविष्यति प्राप्य चैनं वरं राजा कृतकृत्यो भवत्तदा एवं वरं तु सम्प्राप्य हृष्टरोमास पार्थिवः रथोपस्थे धनुः स्थाप्य भूत्वा चैव कृताञ्जलिः ध्यात्वा सरस्वतीं देवीं गणनाथं विनायकं राजा दशरथ स्तोत्रं सौरेरिदमथाकरोत् दशरथ उवाच नमः कृष्णाय नीलाय शिखकण्ठनिभाय च नमो नीलमुखाब्जाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः पुरुषनेत्राय स्थूलरोणे नमो नमः नमो नित्यं शुद्धार्ताय अतृप्ताय नमो नमः नमो दीर्घाय शुष्काय कालदष्ट्राय ते नमः नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः नमो घोराय रौद्राय भीषणाय करालिने नमस्ते सर्वभक्षाय वलीमुख नमोऽस्तु ते सूर्यपुत्रे नमस्तेस्तु भास्करो भयदायिने अधोष्टदृष्टे नमस्तेस्तु संवर्तक नमो नमः नमो मंदगते तुभ्यं नस्त्रिषाय नमो नमः नमो दुःसहदेहाय नित्ययोगरताय च
ज्ञानदृष्टे नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि त्वं राज्यं क्रुद्धो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वयावलोकिताः सर्वे दैन्यमाशो व्रजन्ति ते ब्रह्मा शक्रो यमश्चैव ऋषयः सप्तसागराः राज्यभ्रष्टा भवन्तीह तव दृष्ट्यावलोकिताः देशाश्च नगरग्रामाः द्वीपाश्च गिरयस्तथा सरितः सागराः सर्वे नाशं यान्ति समूलतः प्रसादं कुरु मे सौरे वरदोऽसि महाबलम् एवमुक्तस्तदा सौरिः ग्रहराजो महाबलः अब्रवीच्च शनिर्वाक्यं हृष्टरोमा सभास्करिः शनिरुवाच तुष्टोऽहं तव राजेन्द्र स्तोत्रेणानेन सुव्रता वरं ब्रूहि प्रदास्यामि मनसा यदभीप्सितं दशरथ उवाच प्रसन्नो यदि मे सौरे पीडां कुरु न कस्यचित् देवासुरमनुष्याणां पशुपन्नगपक्षिणां शनिरुवाच ग्रहणाच्च ग्रहाज्ञेयाः ग्रहाः पीडाकरः स्मृताः अदेयोऽपि वरोऽस्माभिः तुष्टोऽहं तु ददामि ते देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः पशुपक्षी मृगा वृक्षाः पीडां मुञ्चन्तु सर्वदा त्वया प्रोक्तमिदं स्तोत्रं यः पठेदिह मानवः एककालं क्वचित् कालं पीडां मुञ्चामि तस्य वै मृत्युस्थानगतो वापि जन्मव्ययगतोऽपि वा पठति श्रद्धया युक्तः शुचिः स्नात्वा समाहितः शमीपत्रैः समभ्यर्च्य प्रतिमां लोहजां मम माशोदनं तिलैर्मिश्रं दद्याल्लोहं तु दक्षिणां कृष्णाङ्गां महिषीं वस्त्रं मामुद्दिश्य द्विजायतये मद्दिने तु विशेषेण स्तोत्रेणानेन पूजयेत् पूजयित्वा जपेत स्तोत्रं भुक्त्वा चैव कृताञ्जलिः तस्य पीडां न चैवाहं करिष्यामि कदाचन गोचरे जन्मलग्ने वा दशाश्वन्तरदशासु च रक्ष्यामि सततं तस्य पीडास्त्वन्यग्रहस्य च अनेनैव प्रकारेण पीडामुक्तं जगद्भवेत् सूत उवाच वरद्वयं तु सम्प्राप्य राजा दशरथस्तदा मेने कृतार्थमात्मानं नमस्कृत्य शनैश्चरं शनिना चाभ्यनुज्ञातः स्वस्थानमगमत् नृपः स्वस्थानं च ततो गत्वा प्राप्तकामो भवत्तदा कोणः शनैश्चरो मन्दः छाया हृदयनन्दनः मार्ताण्डदस्तथा शौरिः पातङ्गिर्गृहनायकः ब्रह्मण्यः क्रूरकर्मा च नीलवस्त्रोञ्जनद्युतिः द्वादशैतानि नामानि यः पठेच्च दिने दिने विषमस्थोऽपि भगवान् सुप्रीतस्तस्य जायते मन्दवारे शुचिः स्नात्वा मिताहारो जितेन्द्रियः तद्वर्णकुसुमैर्युक्तं सर्वाङ्गं द्विजसत्तमाः पूरयित्वान्नपानाद्यः स्तोत्रं यः प्रयतः पठेत् पुत्रकामो लभेत् पुत्रं धनकामो लभेत् धनं राज्यकामो लभेत् राज्यं जयार्थी विजयी भवेत् आयुष्कामो लभेदायुः श्रीकामः श्रियमाप्नुयात् यद्यदिच्छति तत्सर्वं भगवान् भक्तवत्सलः चिन्तितानि च सर्वाणि ददाति च न संशयः चापासनो गृध्ररथस्तु नीलः प्रत्यङ्मुखः काश्यपगोत्रजातः शशोलचापेषु गदाधरो व्यात् सौराष्ट्रदेशप्रभवश्च सौरिः नीलाम्बरो नीलवपुः किरीटी गृध्रासनस्थो विकृताननश्च केयूरहाराद्विभूषिताङ्गः सदास्तु मे मन्दगतिः प्रसन्नः शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने
नमः सर्वात्मने तुभ्यं नमो नीलांबराय च। द्वादशाष्टम जन्मानि द्वितीयांतेषु राशिषु ये ये मे संगता दोषाः सर्वे नश्यन्तु वै प्रभो। सूत उवाच शृणुध्वं मुनयः सर्वे शनिपीडाहरं शुभं शनिप्रीतिकरं स्तोत्रं सर्वाभीष्टफलप्रदं। पुरा कैलासशिखरे पार्वत्यै शङ्करेण च उपदिष्टं शनिस्तोत्रं प्रवक्ष्यामि तपोधनाः। रघुवंशेति विख्यातो राजा दशरथः प्रभुः बभूव चक्रवर्ती च सप्तद्वीपाधिपो बली। कृत्तिकान्ते शनौ याते दैवज्ञैर्ज्ञापितो हि सः रोहिणी शकटं भित्त्वा शनिर्यास्यति साम्प्रतम्। इत्थं सकटभेदेन सुरासुरभयङ्करं द्वादशाब्दं तु दुर्भिक्षं भविष्यति सुदारुणम्। देशाश्च नगरग्रामाः भयभीताः समन्ततः ब्रुवन्ति सर्वलोकानां भयमेतत्समागमम्। एवमुक्तस्तवो वाक्यं मन्त्रिभिः सह पार्थिवः व्याकुलं तु जगद्दृष्ट्वा पौरजानपदादिकं। पप्रच्छ प्रयतो राजा वसिष्ठ प्रमुखान् ऋषीन् समाधानं किमस्यास्ति ब्रूत मे मुनिसत्तमाः। प्रजानां परिरक्षायै सर्वज्ञाः सर्वदर्शिनः तच्छ्रुत्वा मुनयः सर्वे प्रोचुरस्य बलं महत्। शनैश्चरेण शकटे तस्मिन् भिन्ने कुतः प्रजाः अयं योगो ह्यसाध्यं तु शक्रब्रह्मादिभिस्तथा। स तु संचिन्त्य मनसा सहसा पुरुषस्वभः समादाय धनुर्दिव्यं दिव्यायुधसमन्वितं रथमारुह्य वेगेन गतो नक्षत्रमण्डलं सपादयोजनं लक्ष्यं सूर्यस्योपरि संस्थितं। रोहिणीं पृष्ठतः स्थाप्य राजा दशरथस्तदा रथे तु काञ्चने दिव्ये सर्वरत्नविभूषिते हंसवर्णहयैर्युक्ते महाकेतो समुच्चिते दीप्यमानो महारक्त किरीटकटकादिभिः बभ्राज स तदाकाशे द्वितीय इव भास्करः। आकर्णपूर्णचापेन संहारास्त्रं न्ययोजयत। संहारास्त्रं शनिर्दृष्ट्वा सुरासुरभयङ्करं कृत्तिकान्ते तदा स्थित्वा प्रविशन् किल रोहिणीं। दृष्ट्वा दशरथं चाग्रे तस्थौ स भ्रिकुटीमुखः हसित्वा तद्भयात् सौरिर्हृदं वचनमब्रवीत्। पौरुषं तव राजेन्द्र सुरासुरभयङ्करं देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः मयावलोकिताः सर्वे दैन्यमाशो व्रजन्ति ते। तुष्टोऽहं तव राजेन्द्र तपसा पौरुषेण च वरं ब्रूहि प्रदास्यामि मनसा यदभीप्सितं। दशरथ उवाच अद्य प्रभृति मे राष्ट्रे पीडा कार्या न कस्यचित्। रोहिणीं भेदयित्वा तु न गन्तव्यं त्वया शने। सरितः सागराः सर्वे यावच्चन्द्रार्कमेदिनी। द्वादशाब्दं तु दुर्भिक्षं न कदाचिद् भविष्यति। याचितं तु मया सौरे नान्यमिच्छाम्यहं वरम्। एवमस्त्विति सुप्रीतो वरं प्रादात्तु शाश्वतं। कीर्तिरेषा त्वदीया च त्रैलोक्ये संभविष्यति। प्राप्य चैनं वरं राजा कृतकृत्यो भवत्तदा। एवं वरं तु सम्प्राप्य हृष्टरोमा स पार्थिवः रथोपस्थे धनुः स्थाप्य भूत्वा चैव कृताञ्जलिः ध्यात्वा सरस्वतीं देवीं गणनाथं विनायकं। राजा दशरथ स्तोत्रं सौरेरिदमथाकरोत्। दशरथ उवाच नमः कृष्णाय नीलाय शिखिकण्ठनिभाय च। नमो नीलमुखाब्जाय नीलोत्पलनिभाय च।
नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः पुरुषनेत्राय स्थूलरोणे नमो नमः नमो नित्यं शुद्धार्ताय अतृप्ताय नमो नमः नमो दीर्घाय शुष्काय कालदष्ट्राय ते नमः नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः नमो घोराय रौद्राय भीषणाय करालिने नमस्ते सर्वभक्षाय वलीमुख नमोस्तु ते सूर्यपुत्रे नमस्तेस्तु भास्करो भयदायिने अधोष्टदृष्टे नमस्तेस्तु संवर्तक नमो नमः नमो मंदगते तुभ्यं नस्त्रिषाय नमो नमः नमो दुःसहदेहाय नित्ययोगरताय च ज्ञानदृष्टे नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि त्वं राज्यं क्रुद्धो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वयावलोकिताः सर्वे दैन्यमाशो व्रजन्ति ते ब्रह्मा शक्रो यमश्चैव ऋषयः सप्तसागराः राज्यभ्रष्टा भवन्तीह तव दृष्ट्यावलोकिताः देशाश्च नगरग्रामाः द्वीपाश्च गिरियस्तथा सरितः सागराः सर्वे नाशं यान्ति समूलतः प्रसादं कुरु मे सौरे वरदोऽसि महाबलम् एवमुक्तस्तदा सौरिः ग्रहराजो महाबलः अब्रवीच्च शनिर्वाक्यं हृष्टरोमा सभास्करिः शनिरुवाच तुष्टोऽहं तव राजेन्द्र स्तोत्रेणानेन सुव्रता वरं ब्रूहि प्रदास्यामि मनसा यदभीप्सितं दशरथ उवाच प्रसन्नो यदि मे सौरे पीडां कुरु न कस्यचित् देवासुरमनुष्याणां पशुपन्नगपक्षिणां शनिरुवाच ग्रहणाच्च ग्रहाज्ञेयाः ग्रहाः पीडाकरः स्मृताः अदेयोऽपि वरोऽस्माभिः तुष्टोऽहं तु ददामि ते देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः पशुपक्षी मृगा वृक्षाः पीडां मुञ्चन्तु सर्वदा त्वया प्रोक्तमिदं स्तोत्रं यः पठेदिह मानवः एककालं क्वचित् कालं पीडां मुञ्चामि तस्य वै मृत्युस्थानगतो वापि जन्मव्ययगतोऽपि वा पठति श्रद्धया युक्तः शुचिः स्नात्वा समाहितः शमीपत्रैः समभ्यर्च्य प्रतिमां लोहजां मम माशोदनं तिलैर्मिश्रं दद्याल्लोहं तु दक्षिणां कृष्णाङ्गां महिषीं वस्त्रं मामुद्दिश्य द्विजायतये मद्दिने तु विशेषेण स्तोत्रेणानेन पूजयेत् पूजयित्वा जपेत स्तोत्रं भुक्त्वा चैव कृताञ्जलिः तस्य पीडां न चैवाहं करिष्यामि कदाचन गोचरे जन्मलग्ने वा दशाश्वन्तरदशासु च रक्षामि सततं तस्य पीडास्त्वन्यग्रहस्य च अनेनैव प्रकारेण पीडामुक्तं जगद्भवेत् सूत उवाच वरद्वयं तु सम्प्राप्य राजा दशरथस्तदा मेने कृतार्थमात्मानं नमस्कृत्य शनैश्चरं शनिना चाभ्यनुज्ञातः स्वस्थानमगमत् नृपः स्वस्थानं च ततो गत्वा प्राप्तकामो भवत्तदा कोणः शनैश्चरो मन्दः छायाहृदयनन्दनः मार्ताण्डदस्तथा शौरिः पातङ्गिर्गृहनायकः ब्रह्मण्यः क्रूरकर्मा च नीलवस्त्रोञ्जनद्युतिः द्वादशैतानि नामानि यः पठेच्च दिने दिने विषमस्थोऽपि भगवान् सुप्रीतस्तस्य जायते मन्दवारे शुचिः स्नात्वा मिताहारो जितेन्द्रियः तद्वर्णकुसुमैर्युक्तं सर्वाङ्गं द्विजसत्तमाः पूरयित्वान्नपानाद्यः स्तोत्रं यः प्रयतः पठेत् पुत्रकामो लभेत् पुत्रं
धनकामो लभेद्धनम् राज्यकामो लभेद्राज्यं जयार्थी विजयी भवेत् आयुष्कामो लभेदायुः श्रीकामः श्रियमाप्नुयात् यद्यदिच्छति तत्सर्वं भगवान् भक्तवत्सलः चिन्तितानि च सर्वाणि ददाति च न संशयः।